अधूरा नहीं रहता। आपको इतना बुरा लगा सवाल, मैं इसको दूसरे तरीके से पूछ लेती हूँ। मैं इसको दूसरे तरीके से पूछ लेती हूँ। यहाँ दलीलें नहीं, सच्चाई गूंजती है। मैं रीमा पराशर लेकर आती हूँ देश का सच आपके सामने। अभिवादे अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अथ भाजपा इत्येतस्य दलस्य वरिष्ठनेतारः अद्य बिहारराज्ये स्वदलस्य खण्डस्तरीयकार्यकर्तृभिः सह साधयेयुः संवादम्। मेरा बूथ सबसे मजबूत इत्याख्यस्य अभियानस्य माध्यमेन तेषु इतोपि जनयेत् उत्साहभावं प्रधानमन्त्री। इंडी इत्येतया दलीयमहासंयुत्या आसनावण्टनविषयिणी उद्घोषणा भवितुमर्हा। अद्य CPI-ML इत्येतेन दलेन विहिता स्वप्रत्याशिनां घोषणा। NDA इत्यस्य अथ अन्येषां दलानां प्रत्याशिनः प्रपूरयेयुः अद्य नामाङ्कनम्। रक्षामन्त्री राजनाथ सिंहः अद्य दिल्ल्यां ब्राजीलदेशस्य उपराष्ट्रपतिं रक्षामन्त्रिणं च सम्मिल्य साधयेत् संवादम्। देशद्वयमध्ये रक्षाक्षेत्रम् अवलम्ब्य बहुमुखसम्बन्धान् आधृत्य भवेत् समीक्षणमपि। अथ संयुक्तराष्ट्रमानवाधिकारपरिषदर्थं भारतस्य जातं सप्तमवारं चयनम्। अग्रिमवर्षद्वयावधिकः कालः स्यात् भारतस्य। मानवाधिकारान् मौलिकस्वतन्त्रता विषयं च प्रति भारतस्य दृढप्रतिबद्धतायाः एवं जायेत तत्र सततं प्रदर्शनम्। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमन्त्री नरेन्द्र मोदी मेरा बूथ सबसे मजबूत इत्येतस्य अभियानस्य अन्तर्गतम् अद्य भाजपा इत्येतस्य दलस्य खण्डस्तरीयैः कार्यकर्तृभिः साकं संवादं साधयेत्। तावत् प्रधानमन्त्री एतैः दलीयकार्यकर्तृभिः साकं विशिष्य संवादं साधयेत्। तावत् बिहार विधानसभा निर्वाचनमालक्ष्य प्रधानमन्त्री नरेन्द्र मोदी अवदत् यत् दलाय समर्पिताः कार्यकर्तारः बिहारराज्ये राष्ट्रियजनतान्त्रिकसंयुतेः विजयं सुनिश्चेतुं पूर्णमनसा ऊर्जया च सह कार्यं सम्पादयन्ति इति। अवधातव्यमस्ति यत् बिहार विधानसभार्थं निर्वाचनं नवम्बर मासस्य 6-11 च दिनाङ्के मतदानं भविष्यति। तदनु मतगणना तस्य एव मासस्य 14 दिनाङ्के निर्धारिता अस्ति। भारत-मंगोलिया देशयोः मध्ये ह्यः आहत्य 9 संख्याकेषु सन्धिज्ञापनपत्रेषु आदानप्रदानपरं हस्ताक्षरादिकं सम्पन्नम् अभवत्। तावत् प्रधानमन्त्री नरेन्द्र मोदी संयुक्तवार्ताहर सम्मेलनावधौ स्वीये वक्तव्ये विशदितवान् यत् उभयोः देशयोः सम्बन्धाः ऐतिहासिक-सांस्कृतिकरूपेण संयुक्ताः सन्ति। असौ उक्तवान् यत् भारत-मंगोलिया देशयोः रणनीतिकसम्बन्धस्य 10 वर्षाणि सम्पूर्णानि। एतस्यां च दिशि उभौ देशौ रक्षा-सुरक्षा क्षमतानिर्माणादीनां क्षेत्राणां सम्बद्धं सहयोगम् इतोपि संवर्धयतः इति। प्रधानमन्त्र्यनुसारेण उभयोः देशयोः वैश्विकप्रसङ्गेषु अपि समाना एव दृष्टिः अस्ति। असौ स्पष्ट्यकरोत् यत् भारतं हिन्दप्रशान्तक्षेत्रं स्वतन्त्रं नियमसंवलितं गमनागमनार्थं मुक्तम् अथ च समावेशिक्षेत्रं निर्मातुं पूर्णरूपेण समर्थनं प्रददाति इति। अवधेयास्पदमस्ति यत् उभयोः देशयोः राजनयपराः सम्बन्धाः 70 वर्षाणि सम्पूरितवन्तः। सम्मेलनक्रमे प्रधानमन्त्री मोदी मंगोलियादेशीयः राष्ट्रपतिः च प्रैषस्मारकचिटिकां सम्प्रवर्तितवन्तौ। असौ अभिव्यक्तवान् यत् मंगोलिया वास्तव्येभ्यः नागरिकेभ्यः भारतम् आगामि मासात् निःशुल्कम् ई-वीज़ा इति पारगमनानुमतिपत्रं सम्प्रसारयिष्यति। वैश्विक मुद्दों पर हमारा दृष्टिकोण हमारे साझा मूल्यों पर आधारित है। अंतर्राष्ट्रीय मंचों पर हम करीबी साझेदार हैं। हम दोनों देश फ्री, ओपन, इंक्लूसिव और रूल बेस्ड इंडो पैसिफिक का समर्थन करते हैं।
ग्लोबल साउथ की आवाज को सशक्त करने के लिए भी हम मिलकर काम करते हैं। इंडे इत्येतया दलीय महासंयुत्या आसनाबण्टनविषयिणी उद्घोषणा अद्य भवितुमर्हा। तावत् CPI-ML इत्येतेन दलेन स्वप्रत्याशिनां घोषणा विहिता अस्ति। NDA इत्येतस्य अथ अन्येषां दलानां च प्रत्याशिनः अद्य स्वस्वनामाङ्कनं प्रपूरयेयुः इति अवधातव्यं तथ्यम्। रक्षामंत्री राजनाथ सिंह अद्य नवदिल्ल्यां ब्राजीलदेशस्य उपराष्ट्रपतिना गेराल्डो अल्कमिन इत्येतेन सह उपवेशनं कुर्यात्। अत्रान्तरे निर्धारिते उपवेशने ब्राजीलदेशस्य रक्षामंत्री जोस म्यूशियो मोन्टेरियो फिल्हो इत्येषः अपि समुपस्थितः भवेत्। रक्षामन्त्रालयः संसूचितवान् यत् एतस्मिन् उपवेशने उभयोः देशयोः मध्ये निहितानां रक्षासम्बन्धानां समीक्षा अपि जायेत। एतेन सहैव सैन्यरक्षोद्योगसहयोगादिविषयं समेत्य अन्यपारस्परिकमाहात्म्यविषयेषु अपि चर्चा सम्भाव्यते। आगामिने बिहार विधानसभा निर्वाचनाय भाजपा इत्येतेन दलेन 170 संख्याकानां स्वप्रत्याशीनां प्रथमा सूची प्रकाशिता। प्रख्यापितायां सूच्यां तावत् 9 संख्याकेभ्यः महिला प्रत्याशिनीभ्यः स्थानं प्रदत्तम्। भाजपा इति दलम् NDA संयुतेः अन्तर्गतं बिहारराज्यस्य 1,100 संख्याकेभ्यः आसनेभ्यः स्वप्रत्याशिनां नामानि उद्घोषितवत्। NDA इत्येतस्य महत्त्वपूर्णदलत्वेन भाजपा इति दलं सम्प्रति जनतादलेन अथ अन्यैः सहयोगिदलैः सह निर्वाचनसमराङ्गणे अवतरिष्यति। कृत्रिमबुद्धिमत्तायाः आधारभूतावसंरचनाः समेधितुं गूगल इत्येषः समवायः भारते $15 बिलियन मितानां रूप्यकाणां निवेशं करोति। तावदेतन्मध्ये केन्द्रीयमन्त्री अश्विनी वैष्णवः सहर्षम् अभिव्यक्तवान् यत् प्रधानमन्त्रिणः निर्धारितलक्ष्यस्य अनुसारं विश्वस्य बृहत्तमाः समवायाः भारते स्वीयाः आधारभूतावसंरचनाः स्थापयन्ति। एतेन हि पदक्षेपेण नवाचारानुसन्धानादिभ्यः क्षेत्रेभ्यः अथ युवभ्यः अनेके मार्गाः उद्घाटिताः भविष्यन्ति इति। केन्द्रीय गृहसहकारिता मंत्री अमित शाहः ह्यः हरियाणाराज्यस्य मानेसर नगरे NSG इत्याख्यस्य राष्ट्रीय सुरक्षा बलस्य 41तमं स्थापनादिवसम् आलक्ष्य आयोजिते समारोहे मुख्यातिथित्वेन विशेष सहभागं विहितवान्। केन्द्रीय गृहमन्त्री एतस्मिन् अवसरे विशेषे राष्ट्रीय सुरक्षा बलस्य स्पेशल ऑपरेशन्स ट्रेनिंग सेंटर इत्यस्य नाम विशेषाभियानगत प्रशिक्षणकेन्द्रस्य भूमिपूजनमपि सम्पादितवान्। ध्यातव्यमस्ति यत् 84,19-शततमाब्दे NSG इत्याख्यस्य राष्ट्रीयसुरक्षाबलस्य अत्यन्तविशिष्टसमवायस्य आविर्भावः जातः आसीत्। ततः प्रभृति एव राष्ट्रीयसुरक्षाबलेन आतङ्कवाद बन्धकसङ्कटादिभ्यः अनेकविषमस्थितिभ्यः देशं तदखण्डता सम्प्रभुतादिकं च सुरक्षितुम् अत्यन्तं श्लाघनीयं दायित्वनिर्वहणं विहितमस्ति इति। संयुक्तराष्ट्रमानवाधिकारपरिषदर्थं भारतस्य 7मवारं चयनं जातमस्ति। तावत् भारतस्य अग्रिमवर्षद्वयावधिकः कालः निर्धारितः अस्ति। मानवाधिकारान् मौलिकस्वतन्त्रता विषयं च प्रति भारतस्य दृढप्रतिबद्धतायाः तत्र सततं निदर्शनं जायेत इति सबलम् अनुमीयमानमस्ति। अरुणाचलप्रदेशस्य अथुपोपु इत्याख्ये क्षेत्रे संयुक्तनागरिकसैन्यगतं पर्वतारोहणं दिबांग इत्याख्योपत्यकातः अक्टोबर् मासस्य 12 दिनाङ्कादेव आरब्धम्। पर्वतारोहणाभियानमेतद् 20 दिवसावधिकमस्ति इति विज्ञेय तथ्यम्। भारत-चीन-सीमक्षेत्रं निकषा 3,500 मीटर् मितायाम् उच्चस्थित्याम् अवस्थितम् अथुपोपु इत्येतद्धि क्षेत्रम् इदुमिश्मी इत्याख्यया जनजात्या पवित्रस्थलत्वेन पूजनीयं स्वीक्रियते। पर्वतारोहणपरम् अभियानं तावत् क्षेत्रस्य एतस्य गहनाम् आध्यात्मिकताम् अथ ऐतिहासिकं सांस्कृतिकं रिक्थं च सम्प्रदर्शयति। एतेन हि नूनं पूर्वोत्तरदिग्वर्ति भारतस्य सुदूरसीमवर्ति क्षेत्राणि यावत् जनानां सम्प्राप्त्या सह आध्यात्मिकः, सामाजिकः, सांस्कृतिकः च सद्भावः अपि संवर्धितः भवति। साकल्येन पर्वतारोहणपरम् अभियानम् एतत् नागरिकसैन्यशक्त्योः एकीकरणस्य, सामूहिकविश्वासस्य च भावनां
प्रवर्धयति इति निःसंशयम्। निर्वाचनप्रक्रियायां महत्त्वपूर्णं भवति जागरूकतया मतदानं। वस्तुतः बिहार विधानसभा निर्वाचनम् आलक्ष्य स्वीप इत्याख्याय सुव्यवस्थित मतदातृ शिक्षा निर्वाचक सहभागिता कार्यक्रमाय बिहार राज्ये वास्तव्या प्रसिद्धा अभिनेत्री नीतू चंद्रा अपि स्वविशेषयोगं प्रयच्छति। तावत् नीतू चंद्रा इत्येतया अस्मदीयवाहिन्या अपि मतदानार्थं बिहारराज्यस्य नागरिकाः मतमाहात्म्यं विशदय्य सत्प्रेरिताः। सारे वोट्स बहुत ज़रूरी हैं और आपके हाथ में आपका भविष्य है, तो प्लीज़ बाहर आएं और वोट ज़रूर करें, क्योंकि फ्यूचर और प्रेजेंट हमारा है और हमारे लिए है। तो प्लीज़ थोड़ी सी भी लेज़ीनेस ना दिखाएंगे, घर पे नहीं रहेंगे, आपको बाहर आना ही पड़ेगा। प्लीज़ कम आउट एंड वोट। चलचित्र जगति प्रसिद्धा राष्ट्रीय पुरस्कारादिविजेत्री अभिनेत्री निर्मात्री च नीतू चंद्रा एतेन सहैव उत्सवावसरविशेषम् अभिलक्ष्य अपि उक्तवती। अचिरादेव आचरिष्यमाणस्य सूर्यषष्ठीपर्वणः अनुषङ्गेण प्रसारभारत्याः OTT इत्यस्य अध्यन्तर्जालपटले वेव्स् इत्यत्र प्रसारयिष्यमाणं छठ इत्याख्यं चलचित्रम् अवलम्ब्य अपि तया सूचितम्। प्रसिद्धस्य संस्कृतविदुषः आचार्यस्य रामजी ठाकुरवर्यस्य अचिरादेव निधनं जातम्। असौ 90 वर्षदेशीयः आसीत्। तावत् मिथिला वास्तव्यः असौ तादृशः विद्वद्वरेण्यः यः साहित्य अकादेमी पुरस्कारेण, राष्ट्रपतिपुरस्कारेण अथ अन्योन्यविशिष्टैः विद्वदलङ्करणैः सम्मानितः सन् मिथिला विद्वत्परम्परां विशेषतः संवर्धितवान्। तस्य आचार्यस्य कीर्तिः तत्कृतिवैशिष्ट्येन सह सर्वदा राजेत। तावत् आधुनिकः अन्तर्जालमुखः समाजः एतादृशविदुषः महनीयलेखनकार्यविषये इतोपि जागरूकः स्यात्। तदर्थम् आचार्यः राधावल्लभत्रिपाठिवर्यः तमुद्दिश्य श्रद्धाञ्जलिसमर्पणपुरस्सरं सर्वान् सन्दिष्टवान्। साहित्य अकादमी पुरस्कार विभूषितः, राष्ट्रपति सम्मान समलंकृतः महाकवि रामजी ठक्कुरः कीर्तिशेषः संजातः। असौ महाकवि प्रेमरहस्यं, वैदेही पदाङ्कं, बाणेश्वरी चरितामृतं, मातृस्तन्यं, गीतमाधुरी, गोविंदचरितामृतं, पर्यायबंध चरितम् इत्यादि विविध खंडकाव्य, मुक्तक काव्य, महाकाव्यानां प्रणेता वर्तते। अत्यंतं संवेदनशीलः खलु कवि। नैकमोजः प्रसादो वा रसभावविदः कवेः इति माघस्य सदुक्तिं, तथैव प्रसादरम्योजस्वी गरीयो लाघवान्वितम् इति भारवी वचः चरितार्थी कुरुते तदीया कविता। अस्माकं विनम्राः श्रद्धाञ्जलयः। एतेन सहैव वार्तासंस्करणमेतत् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्। वक्त बदला है, तेवर नहीं, दो टूक कहने का है, अंदाज वही। न फेक एजेंडा की बिसात, न झूठ का जाल, सिर्फ तथ्य, तर्क और तीखे सवाल। देखिए मेरे साथ दो टूक, सोमवार से शुक्रवार रात 10 बजे सिर्फ DD न्यूज पर।